முதலில் கணபதி தியானம். ஓம் गणानाम् त्वा गणपतिगम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ महागणपतये नमः. రుద్ర ప్రశ్నం ఆరంభం. ఓం शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे जन्ता च मे हर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे मयच्च मे जीवादुश्च मे दीर्घायुत्तञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे. ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दरिषभे नमः. नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः. या तजिषुः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या जातवतजानो रुद्रमृडजा याते रुद्रशिवा तनोरघोरा पापकाशिनी तजानस्तनुभाषन्तमजा गिरिशन्ताभिजागशीः रामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरुमाहिगंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदजक्ष्मकम् सुमना असत् अध्यपोतदधिभक्ता प्रथमो दैव्योऽभिषक् अहीगिश्च सर्वाञ्जम् भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्लो अरुण उत बभ्रस्सु मङ्गलः ये चेमागम् रुद्रा अभितो दिक्षुः श्रुताः सहस्रशो वैशाखम् हेडजीमहे असौ यो वसर्पति नीलग्रीभो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुरहार्यः उतैनम् विश्वाभूतानि सदृष्टो मृडजातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीषुषे असो ये अस्य सत्त्वा नो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तमुभयोरात्रिजोर्ज्याम् याश्च ते हस्तरिषवः पराता भगवो वप अवतत्यधनुस्त्वगम् सहस्राक्षशतेषु ते निशीर्यशल्यानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपर्जिनो विशल्यो बाणवागम् उत अनेशन्नस्येषव आहुरस्य निषङ्गसिः याते हेतर्मेढुष्टमहस्ते बभूवते धनुः तजास्मान् विश्वतस्त्वमयक्ष्मजा परिभुजा नमस्ते अस्त्वायुधाजानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः असोजयुषुभिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतते नमो नमः सस्मिञ्जराजत्विषीमते पथीनाम् पतते नमो नमो बभ्रुषाय विञ्जाधिनेन्नानाम् पतजे नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतते नमो नमो भवस्य हेत्यै जगताम् पतते नमो नमो रुद्राय तथा विने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतते नमो नमो रोहिताय स्थपतते वृक्षाणाम् पतते नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतते नमो नमो भुवन्पदे वारिवस्कृताय औषधीनाम् पतते नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पतते नमो नमः
वत्सवेताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनां व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिणजिषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निषेरवे परिचराचारण्यानां पतये नमो नमः सृगाविभ्यो जिघागं सद्भ्यो मुष्मतां पतये नमो नमोऽसि मध्यो नक्तञ्चरद्भ्यः प्रगन्धानां पतये नमो नमः पुष्णेषिणे गिरिचराजकुलञ्चानां पतये नमो नमः जिषुमभ्यो धन्भाविभ्यश्च वो नमो नमः आतम्बानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उपनाभ्यस्त्रिगंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो आध्याक्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुगद्भ्यो धन्वगद्भ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मेढुष्टमाय च षुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षेजसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथम य च नमः आशवेताजिराय च नमः शीघ्राय च सेभ्याय च नमः पूर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिसर्गाय च नमो जाम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरेणाय च रथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धिष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे तेषुधिमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्स्याय च नमः काट्याय च नेप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेढ्याय च विद्युत्याय च नमः दीर्घजाय च तप्याय च नमो वात्याय च रेष्म्याय च नमः